ह्रियते नित्यं यत्र च पाठ्यते शुभं तत्र सर्वाणि भूतानि वासमुत्सृज्य दूरतः नारायण परं धानं नरो याति सनातनम् नारायणो मे शिरसि मुकुटे केशवः स्थितः चक्रं रक्षतु मे बाहू कण्ठे मां गदया हरिः नारसिंहोऽग्रतः पातु वराहो मेऽवतु पृष्ठतः नृसिंहः पातु मे प्राणान् मनो रक्षतु माधवः हृषिकेशः कर्णयो पातु नेत्रे चक्रधरः प्रभुः पायाद् गोविन्दो नसायां मुखं श्री